छन्दः कुटुम्बो देवता आसन् शोधने विनियोगः। पृथिवी त्वया धृता लोका देवी त्वं विष्णुना धृता त्वं च धारय मां धत्रे पवित्रं कुरु शासनम्। पृथिव्यै नमः, आधारशक्तये नमः, कूर्मकमलासनाय नमः, यज्ञभूमे नमो नमः। जय ॐ स्योना पृथिवी नो भवानि क्षराणि वेशनि गच्छानः शर्म सपृथाः। पृथिव्यै नमः, प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। दीपक प्रज्वलनम्। दीपो ज्योतिपरं ब्रह्म दीपो ज्योतिर्जनार्दन दीपो हरतु मे पापं साक्षदीप नमोऽस्तु। शुभं भवतु कल्याणम् आरोग्यं सुखसम्पदाम् आत्मज्योतिप्रकाशाय दीपज्योति नमोऽस्तु। दीपनाथ भैरवाय नमः, सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि। ओ दीपदेवरूपस्त्वं कर्म साक्षी अविघ्नकृत् यावत् कर्म समाप्तिर्स्यात् तावस्त्वं सुस्थिरो भवः। प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। हस्ते गन्धाक्षतपुष्पाणि गृहीत्वा स्वस्ति वाचनं मा। ॐ हरिः ॐ मा। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः। पृथिव्यां पयोषधीः पयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः। सन्तु मह्यं मा विष्णोरदाटम।